सवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे द्युतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानः च मे व्यानश्च मे सूश्च मे चित्तञ्च मादितञ्च मे द्यौश्च मे चक्वारिरङ्गुलयोतिश्च पर्यश्च मे वेदिश्च मे दिष्णयाश्च मे सुजश्च मे च मसाश्च मे ग्रावाणश्च मे सरवश्च मे उपरवाश्च मे दिशविणे च मे द्रोणकलशश्च मे वायुव्यानि च मे भूतवृश्च माधवनियश्च मे अग्नीन्द्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरुडाशाश्च मे पचदाश्च मे अवभृतश्च मे स्वगाकारश्च मे इत्यष्टवो ॐ हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्घाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्त्रे च नीयसे च ज्योतिर्दीपं दर्शयामि चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः। ॐ